नमस्ते। वयं पूर्वं दृष्टवन्तः क्रियापदानि न धातवः। क्रियापदानां मूलं धातु। एकैकक्रियापदस्य एकः धातुः भवति। उदाहरणार्थं पठति, तस्य एकः धातुः अस्ति पट्। अनन्तरं लिखति, एकः धातुः अस्ति लिक्। पट् इति धातुतः पठति, पठन्ति, पठामि, पठामः, अपठत्, अपठन् इति रूपाणि भवन्ति। अत्र वयं दृष्टवन्तः केचन धातवः किम् इति प्रश्नस्य उत्तरं स्वीकरोति। ते सकर्मक धातवः। सकर्मकः धातु, सकर्मकः धातु कर्म स्वीकरोति इति अर्थे। उदाहरणार्थं बालकः पठति। किं पठति इत्युक्ते तस्य एकम् उत्तरं भवति। बालकः पुस्तकं पठति, बालकः कथां पठति, बालकः श्लोकं पठति। किं पठति तस्य प्रश्नस्य उत्तरं भवितुम् अर्हति। वाक्ये उत्तरम् उक्तं वा न वा, किन्तु अर्हता अस्ति। वाक्यम् अस्ति, बालकः पठति एव, बालकः पठति, शुद्धं वाक्यं। किन्तु यदा वयं प्रश्नं पृच्छामः किं पठति, तस्य उत्तरस्य सम्भावना अस्ति। तादृशाः धातवः सकर्मक धातवः कर्म स्वीकरोति। अन्य केचन धातवः सन्ति, ते किम् इति प्रश्नस्य उत्तरं न ददाति, अतः उत्तरं भवितुं न अर्हति। उदाहरणार्थं बालिका हसति। किं हसति किमपि उत्तरं न भवति। धावति, युवकः धावति। किं धावति उत्तरं न मिलति। किन्तु युवकः नयति। तत्र एकः प्रश्नं कुर्मः चेत् किं नयति? युवकः पेटिकां नयति, युवकः वस्तु नयति, युवकः पुस्तकं नयति इति एकम् उत्तरं भवति। अतः नयति, पठति, लिखति। किं लिखति? कथां लिखति। बालिका कथां लिखति, माता श्लोकं लिखति इति उत्तरं भवितुमर्हति। अतः पठति, लिखति, खादति, नयति इत्यादि पदानि अथवा इत्यादि धातवः सकर्मकः कर्म स्वीकरोति। यदा कर्मपदं द्वितीयाविभक्तिमध्ये भवति, कर्तृपदं प्रथमाविभक्तिमध्ये भवति। बालकः पठति। अत्र एतस्मिन् वाक्ये पदद्वयमस्ति। बालकः अस्ति, अनन्तरं पठति इति एकं पदमस्ति। पठति पदं क्रियापदं, बालकः पदं कर्तृपदं। कः पठति? बालकः पठति। बालकः कर्ता, अतः कर्तृपदं। कर्तृपदं प्रथमाविभक्तिमध्ये भवति प्रयोगे, कर्तरीप्रयोगे। तत् सर्वं वयम् अनन्तरं पश्यामः। कर्तरीप्रयोगे बालकः पठति। कः पठति? बालकः पठति। अतः बालकः कर्ता। कर्तृपदं प्रथमाविभक्तिमध्ये भवति। कर्तृपदं प्रथमाविभक्तिमध्ये भवति। बालकः पठति, माता पठति, पिता पठति, युवकः पठति, अनन्तरं गच्छति, वाहनं गच्छति, विमानं गच्छति। विमानं प्रथमाविभक्ति। फलं पतति, फलं प्रथमाविभक्ति। शुद्धं
अवगतम्? इदानीं द्वितीयं वाक्यं बालकः पठति। अत्र किं पठति इति प्रश्नं कुर्मः चेत् बालकः श्लोकं पठति इति वाक्यं भवति। प्रथमं वाक्यं बालकः पठति, अत्र पदद्वयं पठति क्रियापदं, बालकः प्रथमाविभक्तिमध्ये अस्ति। द्वितीयवाक्ये बालकः श्लोकं पठति, अत्र पदत्रयम् अस्ति। बालकः कर्तृपदं प्रथमाविभक्तिमध्ये अस्ति, अनन्तरं पठति क्रियापदं, पठति अपि किं सूचयति? प्रथमपुरुष एकवचन वर्तमानकाल लट् प्रथमपुरुष एकवचनं सूचयति, पठति। इदानीं बालकः श्लोकं पठति, अत्र श्लोकं कर्मपदं, किं पठति इत्यस्य उत्तरं कर्म भवति, अतः कर्म श्लोकं कर्मपदं। किन्तु प्रथमाविभक्तिमध्ये श्लोकः सम्यक् अस्ति, श्लोकः सम्यक् अस्ति। इदानीं श्लोकं पठति, श्लोकः सम्यक् अस्ति, प्रथमाविभक्तिश्लोकः। इदानीं श्लोकं पठति, शब्दः अन्ते श्रूयते, अतः इदानीं द्वितीयाविभक्ति कर्म द्वितीयाविभक्तिमध्ये भवति। इदानीं श्रीनिवासः युवकः, श्रीनिवासः गच्छति, श्रीनिवासः गच्छति। इदानीं माता श्रीनिवासम् आह्वयति, माता श्रीनिवासम् आह्वयति। श्रीनिवासः एकः युवकः, सः गच्छति, माता आह्वयति, श्रीनिवासम् आह्वयति। माता कम् आह्वयति? प्रश्नस्य उत्तरं श्रीनिवासम् आह्वयति। युवकः तिष्ठति, पिता युवकं पृच्छति, भवान् कः? युवकः तिष्ठति, प्रथमाविभक्ति, युवकः प्रथमाविभक्ति, तिष्ठति इति क्रियापदं, तिष्ठति क्रियापदं, युवकः कर्ता, अतः कर्तृपदं, युवकः तिष्ठति। इदानीं पिता युवकं पृच्छति, इदानीं युवकः युवकं भवति, कं पृच्छति? युवकं पृच्छति, अतः युवकः युवकं श्रूयते, द्वितीयाविभक्ति कर्म भवति चेत् द्वितीयाविभक्ति रूपम् इदानीं वयं पश्यामः। माता बालकम् आह्वयति, अनन्तरं गुरुः शिष्यं पृच्छति, शिष्यः अस्ति उपविशति, गुरुः शिष्यं पृच्छति, शिष्यः उपविशति, शिष्यः प्रथमाविभक्तिमध्ये अस्ति, उपविशति क्रियापदम्। इदानीं गुरुः शिष्यं पृच्छति, गुरुः प्रथमाविभक्ति, पृच्छति क्रियापदं, कः पृच्छति? गुरुः पृच्छति, अतः गुरुः कर्तृपदं, कर्ता प्रथमाविभक्ति, अतः गुरुः प्रथमाविभक्तिमध्ये अस्ति। गुरुः कं पृच्छति? शिष्यं पृच्छति, अतः एक उत्तरं मिलति, अतः शिष्यपदं कर्मपदं द्वितीयाविभक्तिमध्ये भवति, अतः शिष्यः शिष्यं भवति। तादृशमेव रूपाणि भवन्ति, पर्वतः पर्वतं, वृक्षः वृक्षं, युवकः युवकम्। एते सर्वे अकारान्तपुल्लिङ्गपदानि, एते अहम् उक्तवान्। अकारान्तपुल्लिङ्गपदानां परिवर्तनं कथं भवति इत्युक्ते बालकः बालकम्, अन्ते इं श्रूयते, विसर्गः गच्छति, बालकः अन्ते विसर्गः अस्ति, विसर्गः गच्छति, अन्ते श्रूयते, बालकः बालकं, विद्यालयः विद्यालयम्, अध्यापकः अध्यापकम् इति रूपाणि भवन्ति। पर्वतः पर्वतं, समुद्रः समुद्रं, जनाः समुद्रं पश्यन्ति, आकाशः आकाशं, सूर्यः सूर्यम् इति द्वितीयाविभक्तिमध्ये अन्ते अकारान्तपुल्लिङ्गे इम् श्रूयते। अनन्तरं केवलं सर्वपदानि अकारान्त भवति चेत् अस्माकं सुलभं भवति, किन्तु तादृशं नास्ति।
इदानीम् इकारान्त पुल्लिङ्गपदानि अपि सन्ति। कविः, मुनिः, ऋषिः इत्यादि इकारान्त पुल्लिङ्गपदानि सन्ति। अतः तत्र कविः लिखति, कविः इदानीं प्रथमाविभक्तिमध्ये अस्ति। केन कारणं लिखति क्रियापदं तस्य कर्ता कविः, अतः कर्तृपदं प्रथमाविभक्तिमध्ये भवति। कविः लिखति। इदानीं महाराजः कविं पृच्छति। महाराजः कविं पृच्छति। कविः इदानीं कविं भवति। कविः कविं, मुनिः मुनिं, ऋषिः ऋषिं। एकः बालकः ऋषिं नमति। ऋषिः ऋषिं। पुनः अत्रापि अन्ते इम् श्रूयते। अनन्तरम् उकारान्तः अपि भवति। उकारान्तमध्ये किं भवति? अत्र गुरुः उकारान्त पुल्लिङ्गपदं गुरुः। गुरुं पृच्छति। शिष्यः गुरुं प्रश्नं पृच्छति। अथवा बालकः गुरुं नमति। गुरुः गुरुम् उकारान्तमध्ये अपि तादृशम् उम् एव श्रूयते। अनन्तरं केचन पदानि ऋकारान्तपदानि। उदाहरणार्थं पिता। पिता आकारान्तपदं न, अन्त इति यत् वयं वदामः मूलस्य अन्तः एव। यथा क्रियापदानां मूलं धातुः, तादृशं नामपदानां मूलं प्रातिपदिकं। प्रातिपदिकं मूलमिति इदानीं चिन्तयतु। भवन्तः आरम्भस्तरे सन्ति इति कारणात् एतत् सर्वम् अत्र टेक्निकल् पदानि, संज्ञापदानि। प्रातिपदिकम् एकः संज्ञा, मूलम् एकः धातुः एकः संज्ञा, पदमपि एकः संज्ञा एव। वाक्यम् ईदृशं भवति। रामः लक्ष्मणः सर्वम् एकः संज्ञा। अस्तु, इदानीं किं चलति? पिता मध्ये प्रातिपदिकं पितृ। प्रातिपदिकं पितृ। पितृ एव पिता इति रूपं स्वीकरोति। तद् प्रथमाविभक्तिमध्ये एकवचने पितृ शब्दः पिता भवति। पिता गच्छति, पिता उपविशति, पिता पृच्छति इति पिता। बहु परिचितपदमेव पिता। इदानीं बालकः पितरं पृच्छति। बालकः पितरम् आह्वयति। पिता पितरं भवति। ऋकारान्तपुल्लिङ्गे तत्रापि अन्ते इम् एव श्रूयते। पिता पितरम् इति भवति। भ्राता भ्रातरं, नेता नेतारं। नेता अस्ति, नेतारं जनाः पृच्छन्ति। भ्रातरं सहोदरी भ्रातरं पृच्छति अथवा भ्रातरम् आह्वयति। सहोदरी भ्रातरम् आह्वयति। भ्राता भ्रातरं, पिता पितरम् इति पुल्लिङ्गे एकवचनरूपाणि वयं दृष्टवन्तः। पुनः पुल्लिङ्गे सर्वम् एकवचनमेव भवति वा? बहुवचनमपि भवति। अतः इदानीं बालकः अस्ति चेत् गुरुः बालकं पृच्छति। अन्य एकः बालकः बालकं पृच्छति। अतः एकः बालकानाम् एकः गणः अस्ति चेत् गुरुः बालकान् पृच्छति। बालकान् अन्ते इन् श्रूयते। गुरुः बालकान् पृच्छति। माता पुत्रान् आह्वयति। मातुः 4 पुत्राः सन्ति।
अतः पुत्रान् माता पुत्रान् आह्वयति, माता पुत्रान् नयति। माता इदानीं मन्दिरं गच्छति, माता पुत्रान् नयति, मन्दिरं नयति। अतः पुत्रं नयति, एकः भवति चेत् माता पुत्रं नयति, बहवः भवन्ति चेत् माता पुत्रान् नयति। अतः अकारान्तपुल्लिङ्गे एकवचने इन् श्रूयते, बहुवचने इन् श्रूयते। बालकं द्वितीयाविभक्तिमध्ये कर्मपदं द्वितीयाविभक्तिमध्ये माता बालकं नयति, माता बालकान् नयति, माता पुत्रं पृच्छति, माता पुत्रान् पृच्छति। अतः तादृशमेव रामः रामं रामान्। विद्यालये एस् रामः, पि रामः, के रामः इति बालकाः सन्ति। अतः अध्यापकः रामान् उत्तिष्ठन्तु इति वदति। रामः उत्तिष्ठतु, अनन्तरं रामान् रामं पृच्छति, रामान् पृच्छति। तादृशं वृक्षं पश्यति, वृक्षान् पश्यति। बहवः वृक्षाः सन्ति, वृक्षः अस्ति, वृक्षाः सन्ति। अतः बालकः वृक्षान् पश्यति, वृक्षं पश्यति, वृक्षान् इति इन् श्रूयते अकारान्तपुल्लिङ्गे। द्वितीयाविभक्तिमध्ये बहुवचने इन् श्रूयते। अनन्तरम् अन्य शिलाखण्डं बालकः शिलाखण्डं स्वीकरोति, बालकः शिलाखण्डान् स्वीकरोति। सुधाखण्डं स्वीकरोति, युवती सुधाखण्डं स्वीकरोति, युवती सुधाखण्डान् स्वीकरोति। एकवचने अन्ते इन् श्रूयते, बहुवचने अन्ते इन् श्रूयते। स्पष्टम्? अनन्तरम् इकारान्तपुल्लिङ्ग कविशब्दः। महाराजः कविं पृच्छति, महाराजः कवीन् पृच्छति। कविः अस्ति, कवयः सन्ति। अतः महाराजः पृच्छति, कान् पृच्छति, कवीन् पृच्छति। महाराजः कवीन्, द्वितीयाविभक्ति बहुवचने पुनः इन् एव श्रूयते। कविं पृच्छति, कवीन् पृच्छति, कविम् आह्वयति, कवीन् आह्वयति। कविः कविं कवीन्, मुनिः मुनिं मुनीन्, ऋषिः ऋषिं ऋषीन्, ऋषिं द्वितीयाविभक्ति एकवचनं, ऋषीन् द्वितीयाविभक्ति बहुवचनम्। अनन्तरम् उकारान्तपुल्लिङ्गपदं गुरुः। गुरुं नमति, बालकः गुरुं नमति। गुरुः तिष्ठति, गुरुवः तिष्ठन्ति। अतः बालकः गुरून् नमति, तरुः इत्युक्ते वृक्षः एव। इदानीम् उकारान्तपदं भवति तरुः। बालकः तरुं पश्यति, बालकः तरून् पश्यति। गुरुः गुरुं गुरून्, तरुः तरुं तरून् इति अन्ते इन् एव श्रूयते। अनन्तरं ऋकारान्तपुल्लिङ्गपदं पिता। पिता किं भवति? पिता पितरं, पुत्रः पितरं नमति, बालकः भ्रातरं पृच्छति, एकवचने। सहोदरी भ्रातरं
आह्वयति। भ्राता भ्रातरं द्वितीया विभक्ति एकवचने। इदानीं सहोदरी भ्रातॄन् आह्वयति। भ्रातरम् एकवचने भ्रातॄन्, पिता पितॄन्, भ्राता भ्रातॄन्। स्पष्टं? ऋकारान्ते अन्ते इन् द्वितीया विभक्ति मध्ये बहुवचने इन् श्रूयते। अनन्तरम् अत्र अस्तु, इदानीं स्त्रीलिङ्गे कीदृशपरिवर्तनं भवति इति वयं पश्यामः। स्त्रीलिङ्गे प्रधानतया आकारान्तस्त्रीलिङ्गपदानि भवन्ति, अनन्तरम् ईकारान्तस्त्रीलिङ्गपदानि भवन्ति। आकारान्तस्त्रीलिङ्गे इदानीं बालिका आकारान्तस्त्रीलिङ्गं, माला आकारान्तस्त्रीलिङ्गपदम्, उमा रमा। अत्रापि अन्ते उमा तिष्ठति। अध्यापकः उमां पृच्छति, अन्ते इम् श्रूयते। द्वितीयविभक्ति एकवचने उमा तिष्ठति, उमा एका छात्रा, एका छात्रा। उमां पृच्छति, अध्यापिका उमां पृच्छति। अनन्तरं छात्रा छात्रां पृच्छति, अध्यापकः छात्रां पृच्छति। छात्रा उमा एका छात्रा, अथवा रमा एका छात्रा, रमां पृच्छति, छात्रां पृच्छति। गणेशः अथवा अरविन्दः, अरविन्दः एकः छात्रः, अध्यापकः अरविन्दं पृच्छति अथवा अध्यापकः छात्रं पृच्छति। अत्र छात्रं भवति, अत्र छात्रां। माला मालां, माला अस्ति, मालां पश्यति, मालां पश्यति। मालाम् आनयति, मालां नयति, माता मालां नयति। अतः माला मालां, सीता सीतां। द्वितीयविभक्ति एकवचने आकारान्तस्त्रीलिङ्गे अन्ते उम् श्रूयते। रमा रमाम्, उमा उमां, वसन्ता वसन्तां। स्थालिका स्थालिकां, स्थालिका अस्ति, अहं स्थालिकां स्वीकरोमि इति। पत्रिका, युवकः पत्रिकां पठति, पत्रिका अस्ति, युवकः पत्रिकां पठति। युवकः किं पठति? युवकः पत्रिकां पठति इति। आकारान्तस्त्रीलिङ्गपदानि मध्ये द्वितीयविभक्ति एकवचने अन्ते इम् श्रूयते। सीता सीतां, रमा रमाम्, उमा उमां। अनन्तरं सर्वम् आकारान्तपदानि। अनन्तरं स्त्रीलिङ्गे ईकारान्तपदानि भवन्ति। पार्वती सरस्वती। बालकः पार्वतीं नमति। अनन्तरं गृहिणी, गृहिणीं पृच्छति। एकः अतिथिः आगच्छति, गृहिणीं पृच्छति, गृहिणी गृहिणीं। युवती युवतीम्, अध्यापकः युवतीं पृच्छति, युवती युवतीं। तादृश अन्ते इम् श्रूयते एकवचने। युवतीं, युवतिः, युवती अस्ति, युवतीं पृच्छति, युवतीम् आह्वयति, युवतीम् आह्वयति, इम्। अनन्तरम् अत्र ऋकारान्तस्त्रीलिङ्गपदानि अपि सन्ति। उदाहरणार्थं माता, बहु परिचितपदं माता। बालकः मातरं नमति, बालकः अथवा पुत्रः मातरं पृच्छति। माता द्वितीयविभक्ति एकवचने मातरं भवति।
अस्तु अनन्तरम् अत्र इकारान्तस्त्रीलिङ्गपदमपि भवति। इकारान्तस्त्रीलिङ्गपदं मतिः मतिः मतिं शान्तिः शान्तिं सर्वे शान्तिम् इच्छन्ति शान्तिः शान्तिं मतिः मतिम् इति इकारान्त बुद्धिः स्त्रीलिङ्ग इकारान्त स्त्रीलिङ्गपदानि अपि भवन्ति। अत्रापि अन्ते द्वितीयाविभक्ति एकवचने इम् श्रूयते अनन्तरम् उकारान्तः अपि भवति स्त्रीलिङ्गे धेनुः तिष्ठति धेनुं नमामि अस्माकं सम्प्रदायः अस्ति धेनुमाता अतः धेनुं अनन्तरं धेनुं सेवकः धेनुं नयति सेवकः अथवा सेविका धेनुम् आनयति धेनुं अन्ते इम् श्रूयते। इदानीं द्वितीयाविभक्ति मध्ये तत्र द्वितीयाविभक्ति बहुवचने कीदृशपरिवर्तनं भवति इति वयं पश्यामः। अत्र बालिकाम् अध्यापकः बालिकां पृच्छति अध्यापकः बालिकाः पृच्छति। अत्र प्रथमा विभक्ति बहुवचने बालिकाः बालिका तिष्ठति बालिकाः तिष्ठन्ति अध्यापकः बालिकां पृच्छति अध्यापकः बालिकाः पृच्छति। अत्र आकारान्तस्त्रीलिङ्गे बहुवचने प्रथमाविभक्ति बहुवचनरूपम् अनन्तरं द्वितीयाविभक्ति बहुवचनरूपं समानं भवति। स्पष्टं? बालिका स्थालिका अहं स्थालिकाम् आनयामि अहं स्थालिकाः आनयामि। बालकः पत्रिकां पठति बालकः पत्रिकाः पठति। केवलम् एका पत्रिका न पत्रिकाः सन्ति अतः बालकः पत्रिकाः पठति। अस्तु अनन्तरम् ईकारान्त नदीं पश्यति युवकः अथवा युवती नदीं पश्यति अतः समीपे एव नदी अस्ति नद्यः सन्ति। युवती इदानीं नदीः पश्यति नदीं पश्यति एकवचने नदीं भवति बहुवचने नदीः भवति। द्वितीयाविभक्तिमध्ये नदीः कूपीः अहं जलकूपीं क्रीणामि अतः ईकारान्तस्त्रीलिङ्गे द्वितीयाविभक्तिमध्ये एकवचने इम् श्रूयते नदीं कूपीं हस्तघटीं द्रोणीं बहुवचने द्रोणीम् आनयामि द्रोणीः आनयामि अहं तैलकूपीं नयामि अहं तैलकूपीः नयामि अहं हस्तघटीं क्रीणामि अहं हस्तघटीः क्रीणामि इति रूपाणि भवन्ति। अनन्तरम् अत्र
इकारान्त मतिः श्रुतिः बालिका भवतु नाम भवतु इति अत्रापि मतिः मतिं मतीः तादृशमेव ईः श्रूयते। अनन्तरम् उकारान्ते अपि धेनुः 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 धेनुं नयति धेनुः नयति सेवकः धेनुं नयति सेवकः धेनुः नयति। अनन्तरं ऋकारान्तस्त्रीलिङ्गे किं भवति? ऋकारान्तस्त्रीलिङ्गे मातरं नमति युवकः मातरं नमति युवकः मातृः नमति। पुल्लिङ्गे अन्ते के पितरं नमति युवकः पितरं नमति युवकः पितॄन् नमति। नकारान्तः श्रूयते द्वितीयविभक्ति बहुवचने ऋकारान्तपदेषु ऋकारान्तप्रातिपदिकं भवति। ऋकारान्त अस्तु प्रातिपदिकं पिता माता ऋकारान्तपदानि। अत्र किं भवति ऋकारान्तस्त्रीलिङ्गे बहुवचने इन् न श्रूयते। मातरं नमति मातृः विसर्ग एव मातृः नमति मातृः नमति स्वश्रूः नमति स्वसा सहोदरी स्वसारं नमति स्वश्रूः नमति इति रूपाणि भवन्ति। अन्ते विसर्ग एव श्रूयते बहुवचने। अनन्तरं उकारान्त अपि दृष्टवन्तः सर्वं दृष्टवन्तः स्त्रीलिङ्गे। नपुंसकलिङ्गे वदामः। नपुंसकलिङ्गे अकारान्त तत्र रूपं किं भवति? वनं मन्दिरं भवनं सर्वम् अकारान्त नपुंसकलिङ्गपदानि। अत्र यदा नपुंसकलिङ्गपदं भवति तदा प्रथमाविभक्तिरूपाणि एव द्वितीयाविभक्तिमध्ये भवन्ति। समानरूपं स्वीकरोति। वनम् अस्ति समीपे वनम् अस्ति अहं वनं गच्छामि। अत्र प्रथमवाक्ये वनम् अस्ति वनं प्रथमाविभक्तिमध्ये अस्ति एकवचनम्। अनन्तरम् अहं वनं गच्छामि अहमेव कर्ता। अत्र वनं कर्मपदं द्वितीयाविभक्ति स्वीकरोति पुनः प्रथमाविभक्तिवत् वनमेव भवति वनं वनं। किन्तु पुल्लिङ्गे किं भवति? श्लोकः श्लोकं भवति। स्त्रीलिङ्गे स्थालिका स्थालिकां भवति। अत्र वनं वनं द्वयमपि एव अन्ते श्रूयते। प्रथमाविभक्तिमध्येपि वनं द्वितीयाविभक्तिमध्येपि वनं। बहुवचने वनानि वनानि समीपे वनानि सन्ति अहं वनानि गच्छामि। अत्र वनानि पुनः द्वितीयाविभक्तिमध्ये समानरूपं भवति। प्रथमाविभक्तिमध्ये यत् रूपं भवति तदेव भवति द्वितीयाविभक्तिमध्ये नपुंसकलिङ्गेषु। अकारान्त पदानि नपुंसकलिङ्गपदं वयं दृष्टवन्तः। भवनं मन्दिरं एतत् सर्वं गृहम्। अनन्तरम् अत्रापि वारी नपुंसकलिङ्गे वारि वारिणि वारीणि इकारान्त वारि भवति। अत्र वारिणि पुनः वारि एव। वारि इत्युक्ते जलं। वारि वारि प्रथमाविभक्तिमध्ये यत् अस्ति तदेव भवति। एकवचने द्वितीयाविभक्ति एकवचने वारि। अनन्तरम् उकारान्ते मधु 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 मधुरमस्ति अहं मधु पिबामि। मधु मधु एव भवति। अत्र अन्ते न श्रूयते। मधु मधु एव। केन कारणेन मधु प्रथमाविभक्तिमध्ये अस्ति तदेव द्वितीयाविभक्तिमध्ये अपि भवति नपुंसकलिङ्गे। मधु एक नपुंसकलिङ्गपदम् उकारान्त नपुंसकलिङ्गपदम्। अतः मधु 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 क्रीणामि अहं मधु क्रीणामि। मधु रुचिकरम् अस्ति अथवा मधु सम्यक् अस्ति प्रथमाविभक्ति अहं मधु क्रीणामि। ईदृशरूपाणि भवन्ति। वयम् इदानीं प्रथमाविभक्तिमध्ये
पुल्लिङ्गे अकारान्त अनन्तरम् इकारान्त उकारान्त ऋकारान्त पदानाम् एकवचने बहुवचने च द्वितीयविभक्तिरूपाणि वयं दृष्टवन्तः। तादृशमेव अत्र स्त्रीलिङ्गे आकारान्त ईकारान्त इकारान्त उकारान्त पदानामपि एकवचनम् अनन्तरं बहुवचनम्। इदानीं पाठः तु द्वितीयविभक्तिपाठः, अतः द्वितीयविभक्तिरूपाणि विभक्तिरूपाणि पाठयितुं वयम् आधारभूतविषये प्रथमाविभक्ति स्वीकृत्य प्रथमाविभक्ति उक्त्वा वृक्षः वृक्षं तादृशं वयं दृष्टवन्तः। अनन्तरं नपुंसकलिङ्गे अपि अकारान्तनपुंसकलिङ्गपदानि इकारान्तनपुंसकलिङ्गपदानि उकारान्तनपुंसकलिङ्गपदानि तेषामपि रूपाणि वयं दृष्टवन्तः। तत्र इदानीं वयं जानीमः नपुंसकलिङ्गमध्ये प्रथमाविभक्तिमध्ये यत् रूपमस्ति तदेव द्वितीयाविभक्तिमध्ये भवति। प्रथमाविभक्ति एकवचने यत् रूपं तदेव द्वितीयाविभक्ति एकवचने समानरूपं। प्रथमाविभक्ति बहुवचने यत् रूपमस्ति तदेव द्वितीयाविभक्ति बहुवचने अपि भवति इति तत्रापि वयम् अकारान्त इकारान्त उकारान्त वयं दृष्टवन्तः। एतत् सर्वम् आरम्भे किञ्चित् कठिनम् इति दृश्यते, किन्तु वास्तविकरीत्या कठिनं नास्ति, बहु सुलभं भवति। एक पद्धतिः अस्ति, श्रूयते इन् श्रूयते, स्त्रीलिङ्गे इ तत्रापि एकवचने इं भवति, अत्र बहुवचने इ यदपि नदीः भवति, कूपीः भवति, विसर्गः श्रूयते। सर्वम् अभ्यासेन सर्वं सुलभं भवति एव।